ओम श्री सत्यनारायण भगवान की जय। ओम नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं चैव ततो जयमुदीरयेत्। एकदा मुनिः सर्वे सर्वलोकहिते रताः सुरम्ये नैमिषारण्ये गोष्ठीं चक्रुर्मनोरमां। तत्रान्तरे महातेजा व्यासशिष्यो महायशा सूतः शिष्यगणैर्युक्तः समायातो हरिमस्मरन्। समायान्तं समालोक्य सूतं शास्त्रार्थपारगं नेमुः सर्वे समुत्थाय शौनकाद्यास्तपोधना। सोऽपि तान् सहसा भक्त्या मुनिन् परं वैष्णवान् ननाम दण्डवत् भूमौ सर्वधर्मविदां वरासने महाबुद्धिस्तैर्दत्ते मुनिषत्तमः। उवाच सदसो मध्ये सर्वैः शिष्यगणैर्वृतः तत्रोपविष्टं तं श्रुतं शौनको मुनिषत्तमः। बद्धाञ्जलिरिमां वाचमुवाच विनयान्वितः। शौनक उवाच महर्षे सूत सर्वज्ञ कलिकाले समागते केनोपायेन भगवन् हरिभक्तिर्भवेन्नृणां। कलौ सर्वे भविष्यन्ति पापकर्म परायणाः वेद विद्याभीनाः तेषां श्रेयः कथं भवेत्। कलावन्नगतः प्राणाः लोकाः स्वल्पायुषस्तथा निर्धनाश्च भविष्यन्ति नाना पीडा प्रपीडिताः। प्रयाससाध्यं सुकृतं शास्त्रेषु श्रूयते द्विजा तस्मात् केऽपि करिष्यन्ति कलो न सुकृतं जनाः। सुकृतेषु विनष्टेषु प्रवृत्ते पापकर्मणि सवंसाः प्रलयं सर्वे गमिष्यन्ति दुराशया। स्वल्पश्रमैरल्पवित्तैरल्पकालेश्च सत्तमा यथा भवेन् महापुण्यं तथा कथय सूतनः। जस्योपदेशता पुण्यं पापं वा कुरुते जनः स तद्भागी भवेन् मर्त्य इति शास्त्रे सुनिश्चितं। पुण्योपदेशी सदया कैतवैश्च विवर्जितः पापायन विरोधी च चत्वारः केशवोपमा। ज्ञानं सम्प्राप्य संसारे यः परेभ्यो न यच्छति ज्ञानरूपी हरिस्तस्मै प्रसन्नैव नेक्षते। ज्ञानरत्नैश्च रत्नैश्च परसन्तोषकृन्नरः स ज्ञेयः सुमते नूनं नररूपधरो हरि। व्रतेन तपसा किं वा प्राप्स्यते वाञ्छितं फलं तत्सर्वं श्रोतुमिच्छामि कथयस्व महामते। त्वमेव मुनिशार्दूलः वेद वेदांग पारगः त्वदृतेन हि भक्तान्यो यतस्त्वं व्यासशासितः। सूतोवाच धन्योऽसि त्वं मुनिश्रेष्ठः त्वमेव वैष्णवाग्रणीः यतः समस्तभूतानां हितं वाञ्छसि सर्वदा शृणु शौनकोवाच वक्ष्यामि यत्त्वया श्रोतुमिष्यते। शृणु शौनक वक्ष्यामि यत्त्वया श्रोतुमिष्यते। नारदेनैव मुक्तः सन् भगवान् कमलापति सुरसै जथेवाह तत्क्षणोध्वं समाहिता। जय जय श्री सत्यनारायण व्रत कथायां प्रथमः श्री सत्यनारायणार्पणमस्तु। एकदा नारदो योगी नरानुग्रह कांक्षया पर्यटन विविधान लोकान् मर्त्यलोकमुपागतः। तत्र दृष्ट्वा जनाः सर्वे नाना दुःख समन्विता नाना योनि समुत्पन्नाः क्लिश्यन्ते पापकर्मभिः। केनोपायेन चैतेषां दुःखनाशो भवेत् ध्रुवमिति संचिन्त्य मनसा विष्णुलोकं गतस्तदा। तत्र नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रधरं देवं वनमाला विभूषितं दृष्ट्वा तं देवदेवे समस्तोतुं समुपचक्रमे। नारदोवाच नमस्ते वाङ्मनोतीतरूपायानन्दशक्तये रूपायानन्तशक्तये आदिमध्यान्तहीनाय निर्गुणाय गुणात्मने सर्वेषां आदिभूताय भक्तानां आर्तिनाशिने। स्तुत्वा स्तोत्रं ततो विष्णुर्नारदं प्रत्यभाषत। श्रीभगवानुवाच किमर्थमागतोऽसि त्वं किन्ते मनसि वर्तते कथयस्व महाभाग तत्सर्वं कथयामि ते। नारदोवाच मर्त्यलोके जनाः सर्वे नानाक्लेशसमन्विताः नाना योनि समुत्पन्नाः पच्यन्ते पापकर्मभिः तत्कथं समयेन्न लघुपायेन तद्वद श्रोतुमिच्छामि तत्सर्वं कृपास्ति यदि ते मयि। श्रीभगवानुवाच साधु पृष्ठं तया वत्स लोकानुग्रह काम्यया यत्कृत्वा मुच्यते मोहात् तत्क्षणस्व वदामि ते। व्रतमस्ति महापुण्यं स्वर्गे भुवि च दुर्लभं तव स्नेहान् मया विप्र प्रकाशे क्रियते धुना। सत्यनारायणस्येदं व्रतं सम्यक् विधानतः कृत्वा सद्यः सुखं भुक्त्वा पडत्र मोक्षमालभेत्। तच्छ्रुत्वा भगवद्वाक्यं नारदः पुनरब्रवीत्। नारदोवाच किं फलं किं विधानं च कृतं केन व्रतोत्तमं तत्सर्वं विस्तरात् ब्रूहि कदा कार्यं हि तद्व्रतं। श्रीभगवानुवाच दुःखशोकादिशमनं धनधान्य प्रवर्धनं सौभाग्य सन्ततिकरं सर्वत्र विजयप्रदं। यस्मिन् कस्मिन् दिने मर्त्यो भक्ति श्रद्धा समन्वितः न सत्यनारायणं देवं यजेत् तुष्टो निशामुखे। ब्राह्मणैर्बान्धवैश्चैव सहितो धर्म तत्पर नैवेद्यं भक्तितो दद्यात् सपादं भक्ष्यमुत्तमं ब्रह्माफलं घृतं क्षीरं गोधूमस्य च चूर्णकम् अभावे शालिचूर्णं वा शर्करा च गुडं तथा सपादं सर्वभक्ष्यानि एकीकृत्य निवेदयेद् विप्राय दक्षिणां दद्यात्। कथां श्रुत्वा जनैः सह ततश्च बन्धुभिः सार्धं विप्रेभ्यः प्रतिपादयन् प्रसादं भक्षेत् भक्त्या नृत्यगीतादिकं चरेत्। ततः स्वगृहं गच्छेत् सत्यनारायणं स्मरन्। एवं कृते मनुष्याणां वाञ्छा सिद्धिर्भवेत् ध्रुवं विशेषतः कलियुगे नान्योपायोऽस्ति भूतले। कथां सम्यक् प्रवक्ष्यामि कृतं जैन पुरादिजा। कश्चित् काशीपुरीवासे विप्रासीच्च निर्धनः सुधा तृष्णाकुलो भूत्वा सततं भ्रमते महिं दुःखितं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मणप्रियः वृद्धब्राह्मणरूपः सन् पप्रच्छ द्विजमादरात्। किमर्थं भ्रमसे महिं कृष्णां सुदुःखिता तत्सर्वं श्रोतुमिच्छामि कथ्यतां यदि रोचते। विप्रोवाच ब्राह्मणोऽति दरिद्रोऽहं भिक्षार्थं भ्रमते महिम् उपायं यदि जानासि कृपया कथय प्रभो। वृद्धब्राह्मणोवाच सत्यनारायणो विष्णुर्वाञ्छितार्थफलप्रदः तस्य त्वं शार्दूलः कुरुस्व व्रतमुत्तमं यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः। विधानस्य व्रतस्यास्य विप्राया भाष्य संगतं सत्यनारायणो देवस्तत्रैवान्तर्धीयत। तथा प्रातः करिष्यामि व्रतं मनसि चिन्तितमिति संचिन्त्य विप्रोसो रात्रौ निद्रां न चालभत। ततः प्रातः समुत्थाय सत्यनारायण व्रतं करिष्ये
हंस संकल्प्य भिक्षार्थमगमद्विजा तस्मिन्नेव दिने विप्र प्रचुरं द्रव्यमाप्तवान् तेनैव बन्धुभिः सार्धं सत्यस्य व्रतमाचरत् सर्वदुःख विनिर्मुक्तः सर्वसम्पत्समन्वितः बहु स द्विजश्रेष्ठो व्रतस्यास्य प्रभावतः ततः प्रभृति कालं च मासि मासि व्रतं कृतं सुकोवाच एवं नारायणाद्देवाद् व्रतं ज्ञात्वा द्विजोत्तमः सर्वपाप विनिर्मुक्तो दुर्लभं मोक्षमाप्नुयात् व्रतं चेतद् यदा विप्र पृथिव्यां सञ्चरिष्यति तदेव सर्वदुःखं हि नराणां च विनश्यति एवं नारायणेनोक्तं नारदाय महात्मने जय जय शिव सत्यनारायण व्रत कथायां द्वितीय मया प्रकृतं विप्रगमन्यत् कथयामि ते सौनकोवाच तस्माद् विप्रव्रतं केन पृथिव्यां चरितं मुने तत्सर्वं श्रोतुमिच्छामि श्रद्धास्माकं प्रजायते सूतोवाच नध्वं मुनिः सर्वे तस्माद् जयन् कृतं भुवि एकदा स द्विजवरो यथा विभव विस्तरे बन्धुभिः स्वजनैः सार्धं व्रतं कर्तुं समुद्यत तस्मिन्नन्तरे काले काष्ठकेतुः समागतः काय बहिष्काष्ठं च संस्थाप्य विप्रस्य मन्दिरं ययो तृष्णया पीडितात्मा स विप्रं दृष्ट्वा तथाविधं प्रणिपत्य द्विजं प्राह किमिदं क्रियते त्वया कृते किं फलमाप्नोति विस्तराद् वद मे प्रभो विप्रोवाच सत्यनारायणस्येदं व्रतं सर्वेप्सितप्रदं दुःखशोकादिशमनं सर्वत्र विजयप्रदं धनधान्यसन्ततिकरं करं सर्वेषामीप्सितप्रदं जस्य प्रासादान् मे सर्वं धनधान्यादिकं महत् ततस्तु तद्व्रतं ज्ञात्वा काष्ठा कर्ताति हर्षिता पपोजलं प्रसादं च भुक्त्वा तन्नगरं ययो सत्यनारायणं देवं चिन्तयन् स्थिरमान् स काष्ठं विक्रीय नगरे प्राप्स्यते चादि यद्धनं तेनैव सत्यदेवस्य व्रतं सम्यक् करोम्यहमिति संचिन्त्य मनसा काष्ठं कृत्वा तु मस्तके जगां नगरे रम्ये धनिनां यत्र संस्थिते तद्दिने काष्ठमूल्यं च द्विगुणं प्राप्तवान् असौ तथा प्रसन्नहृदया सुपक्वं कदलीफलं शर्कराग्रदुग्धं च गोधूमस्य च चूर्णकं प्रत्येकं तु सपादं च गृहीत्वा स्वगृहं ययो ततो बन्धून् समाहूय चकार विधिवत् व्रतं तद्व्रतस्य प्रभावेन धनपुत्रान्वितो भवति लोके सुखं भुक्त्वा चान्ते सत्यपुरं जयो पुनरन्यत् प्रवक्ष्यामि शृणुध्वं मुनिषत्तमा जय जय श्री सत्यनारायण व्रत कथायां तृतीयः आसीदुल्कामुखो नाम नृपतिर्बलिनां वरजितेन्द्रियः सत्यवादी ययो देवालयं प्रति दिने दिने धनं दत्त्वा द्विजान् संतोषयन् सुधे भाजातस्य प्रमुग्धा च सरोजवतना सति सत्यव्रतं भद्रशिला सिन्धुतीरे करुन्मुने तस्मिन्नन्तरे तत्र साधुरेकः समागतः वाणिज्यार्थं बहुधने रत्नादि परिपूरितं नावं संस्थाप्य तत्तीरे जगां तत्तटं प्रति दृष्ट्वा तत्व्रतं सम्यक् प्रपच्य विनयान्वितः साधुर्वाच किमिदं कुरुषे राजन् भक्तियुक्तेन चेतसा प्रकाशं कुरु तत्सर्वं श्रोतुमिच्छामि साम्प्रतं राजोवाच पूजनं क्रियते साधु विष्णुरतुलते स व्रतं च स्वजनैः सार्धं पुत्रादि प्राप्स्यते मया प्रत्युवाच ततो नत्वा राजानं मधुरं वचः साङ्गं कथय मे राजन् व्रतमे तत् करोम्यहं ममापि सन्ततिर्नास्ति सत्यमे तद्ब्रवीम्यहं ततो विधानतो राजा कथयामस्तद्व्रतं राज्ञो मुखाद् व्रतं श्रुत्वा परं हर्षमवाप्तवान् ततो निवर्त्य वाणिज्यासानन्दो गृहमागतः भारजाय्ये कथितं सर्वं व्रतं च सन्ततिप्रदं तदा व्रतं करिष्यामि यदा मे सन्ततिर्भवेत् कस्मिंश्चित् दिवसे तस्या भारजाली लीलावती सती गर्भयुक्तानन्दचित्ता भवद्धर्मपरायणा पूर्णे मासे ततो जाता बालिका चाति निर्मला दिने दिने वर्धमाना शुक्लपक्षे यथा शशि ततो वनिकसुताया स जातकर्मादिकं चरण नाम्ना कलावती चेति तन्नामकरणं कृतं ततो लीलावती प्राह स्वामिनं मधुरं वचः न करोषि किमर्थं वा पुरा यच्च प्रतिश्रुतं विवाह संयुक्तस्य करिष्यामि व्रतं प्रियेति वार्धं समाश्वास्य जगां नगरं प्रति ततः कलावती कन्या वर्धिता पितृवेश्मनि दृष्ट्वा कन्यां ततः साधुर्नगरे बन्धुभिः सह मन्त्रयित्वा दूतं प्रेष्यामः धर्मविद विवाहार्थं च कन्याया वरं श्रेष्ठं विचारयन् तेनाज्ञप्तस्य दूतोऽसौ काञ्चनं नगरं ययो तस्मादेकं वणिक्पुत्रं श्रमादायागतो हि सा दृष्ट्वा तु सुन्दरं बालं वणिक्पुत्रं गुणान्वितं ज्ञातिभिर्बन्धुभिः सार्धं परितुष्टेन चेतसा दत्तवान् साधुपुत्राय कन्यां विधिविधानता ततो भाग्यवशात् तेन विस्मृतं व्रतमुत्तमं विवाहसमयेऽप्यस्यास्तेन रुष्टो भवद्विभुः ततः कालेन क्रियता निजकर्म विशारदः वाणिज्यार्थं गतः शीघ्रं जामात्रा सहितो वणिकरत्नसारपुरे रम्ये गत्वा सिन्धुसमीपतः वाणिज्यं कुरुते साधुर्जामात्रा श्रीमता सह पुरी निर्माय नगरे चन्द्रकेतो नृपस्य च एतस्मिन्नेव काले तु सत्यनारायणः प्रभु भ्रष्टप्रतिज्ञमालोक्य शापं तस्मै प्रदत्तवान् स्वः प्रभृति कियत्कालं महद्दुःखं भविष्यति तस्मिन्नेव दिने राज्ञो धर्मादाय तस्करः तेनैव वर्त्मना यातः पृष्ठदेशं विलोक्यं तेन दूतान् समाहूय निजमाज्ञां च दत्तवान् तत्पश्चादाप्तान् दूतान् दृष्ट्वा भीतेन चेतसा धनं संस्थाप्य तत्रैव गतः शीघ्रमलक्षितः ततो दूताः समायाता यत्रास्ते सज्जनो वणिक् दृष्ट्वा नृपधनं तत्र बद्ध्वा दूता वणिक्सुतो हर्षयुक्ता धावमाना उचुर्नृपसमीपतः तस्करो द्वौ समानीतो विलोक्याज्ञापय प्रभो तेनागतः ततः शीघ्रं दृढं बद्ध्वा तुता उभो स्थापितव्यो महादुर्गे कारागारे विचारयन् जय जय श्री सत्यनारायण व्रतकथायां चतुर्था मायया सत्यदेवस्य न सुतं च तयोर्वचः तयोर्धनं राज्ञा गृहीतं चन्द्रकेतुना तच्छापा च तयोर्गेहे भारजा च दुःखिताभवत् चौरेणापहृतं सर्वं गृहे यच्च स्थितं धनमादिव्याधिसमायुक्ता क्षुत्पिपासाति पीडिता न चिन्ता परा भूत्वा
भ्रमते च गृहे गृहे तथा कलावती कन्या भ्रमते प्रतिवासरम् एकस्मिन् दिवसे रात्रौ सुतार्ता द्विजमन्दिरं गत्वा पश्यद्वृतं तत्र सत्यनारायणस्य चौपवेशे कथां श्रुत्वा वरं सम्प्राप्य वाञ्छितं प्रसादं भक्षणं कृत्वा एव रात्रौ गृहं प्रति ततो लीलावती कन्यां भर्त्सयामास्तां वृषं पुत्री रात्रौ सुता कुत्र किं ते मनसि वर्तते द्विजालये व्रतं माता दृष्टं वाञ्छित सिद्धिदं तच्छ्रुत्वा कन्यका वाक्यं व्रतं कर्तुं समुद्यता ससुता सा वनिभार्या सत्यनारायणस्य च व्रतं हि कुरुते साध्वी बन्धुभिः स्वजनैः सह भर्तृजा मातरो क्षिप्रमागच्छेतं निजाश्रमम् इति देवं वरं याचे सत्यदेवं पुनः पुनः प्रार्थं च भर्तुर्मेधा मातु क्षन्तुमर्हसि व्रतेन तेन तुष्टोऽसु सत्यनारायण प्रभु दर्शयामास स्वप्ने हि चन्द्रकेतुं नृपोत्तमं बन्धनान्मोचय प्रातर्वणिजो निपषत्तमः देयं धनं च तत्सर्वं विधियुक्तं हितं च यद्मोचत्वं नाशिष्यामि स्वराज्यधनपुत्रकं यमाभास्य राजानं ज्ञानगम्यो भवत् प्रभु तथा प्रभात समये राजा च स्वजनैः सह उपविश्य सभामध्ये प्रापवर्जनान् प्रतिबद्धो महाजनो शीघ्रं मोचयध्वं वनिक्षुतो इति राज्ञो वचः श्रुत्वा मोचयित्वा महाजनो समानीय नृपस्याग्रे पुरुषुस्ते विनयान्विता अनितो वनिपुत्रो मुक्तो निकटबन्धनात् ततो महाजनो नत्वा चन्द्रकेतुं नृपोत्तमं स्मरन्तो वृत्तान्तं विस्मयाद् भयविह्वलो राजा वनिक्षुतो वीक्ष्य प्रोवाच सादरं गच्छ देवात् प्राप्तं महद्दुःखम् इदानीं नास्ति ते भयम् इदानीं कर्तुमुचितं क्षौरकर्मादिकं च ततो निर्भाग्यया सर्वं नित्यकृत्यं समाप्य च शुक्लाम्बरधरो शीघ्रं सभामध्ये समागतो ततो नृपवरः श्रीमान् रत्नविभूषणैः पुरस्कृत्य वनिपुत्रो वत्सा प्रीणयन् भूषं पुराणीतं जयद्रव्यं द्विगुणीकृत्य दत्तवान् प्रोवाचतो ततो राजा गच्छ साधो निजाश्रमं राजारं प्रणिपत्याः गन्तव्यं तत्प्रसादतः जय जय श्री सत्यनारायण व्रतकथायां पंचमा सूतोवाच यात्रां कृत्वा ततः साधुर्मङ्गलाचारपूर्विकां रामनाय धनं दत्त्वा सहर्षं नगरम् एव कियत् दूरे गते साधु सत्यनारायणः प्रभु जिज्ञासां कृतवान् साधो किमस्ति चरणौ तव ततो महाजनो मतु हेलया च प्रहस्य च कथं पृच्छसि भो दण्डीं मुद्रां किं लब्धुमिच्छसि लतापत्रादिकं चैव वर्तते तरणो मम निष्ठुरं स वचः श्रुत्वा सत्यं भवतु तद्वच एव भुक्त्वा गतः शीघ्रं दण्डितस्य समीपतः गते दण्डिनि साधुस्य कृत्य नित्यक्रियस्तदा उत्थितां तरुणीं दृष्ट्वा विस्मयं परमं एव लतापत्रादिकं दृष्ट्वा मूर्छितो निपतः भुवि लब्धसंज्ञो वनिपुत्रः ततः चिन्तान्वितो भवज्जामाता दुहितो कान्तो वचनं चेदमब्रवीत् किमर्थं कुरुषे शोकं शापो दत्तस्य दण्डिना शक्यते तेन सर्वं हि कर्तुं हर्तुं न संशयः अतस्य शरणं याहि वाञ्छितार्थो भविष्यति जामातु सवतः श्रुत्वा तत्सकाशं गतः सदा दृष्ट्वा तु दण्डिनं भक्त्या नत्वा प्रोवासादरं मया दुरात् पुनः देव मुग्धेन तब मायया यदुक्तं तद्वचो न तदुसम्य क्षन्तुमर्हसि यतः परिहिता सर्वे क्षमासारा हि साधवः पुनः पुनस्ततो नत्वा रुरोधशोकविह्वला तमुवाच ततो दण्डे विल्पन्तं विलोक्य च मारोदे शृणु मे वाक्यं मम पूजा बहिर्मुखा मामवज्ञाय दुर्बुद्धे लब्धा लाथं दुःखं मूढमो तच्छ्रुत्वा भगवद्वाक्यं स्तुतिं कर्तुं समुद्यतः साधुरुवाच तन्माया मोहिता सर्वे ब्रह्माद्यास्ते दिवोक्सा न जानन्ति गुणं रूपं तवाश्चर्यमिदं विभो मूढोऽहं प्राक् कथं जाने मोहितस्तन्माया प्रसीद पूजयिष्यामि यथा विभो विस्परे पुत्रं वित्तं च समृद्धिं पाहि मां शरणागतं श्रुत्वा स्तवादिकं वाक्यं परितुष्टो जनार्दन वरं च वाञ्छितं दत्त्वा तथैवान्तर्गृह्यत ततो सुनावमारुह्य दृष्ट्वा रत्नादिपूरितां कृपया सत्यदेवस्य सफलं वाञ्छितं मम इत्युक्त्वा स्वजनैः सार्धं पूजां कृत्वा यथाविधि हर्षेण माता साधु प्रयाणं चाकरोत् तदा नावं संवाह्य वेगेन स्वदेशमगमत्तदा ततो जामातरं प्राह पश्यवत्स पुरीं मम दूतं च प्रेषयामास निर्वृत्तस्य रक्षकं ततो स्वनगरं गत्वा साधुर्भार्यां विलोक्य च प्रोवाच वाञ्छितं वाक्यं नत्वा बध्नाञ्जलिस्तदा तटे तु नगरस्यैव जामात्रा सहितो वनिकागतो बन्धुवर्गस्य धनिर्बहुविधैस्तथा श्रुत्वा दूतस्य तद्वाक्यं महाहर्षयुता सती सत्यपूजां ततः कृत्वा प्रोवाच तनुजां प्रति ददामि शीघ्रमागच्छ साधु संदर्शनाय च इति मातृ च श्रुत्वा व्रतं कृत्वा समाप्य च प्रसादं च परित्यज्य गता सापि पतिं प्रति तेन रुष्टा सत्यदेवो भर्तारं तरुणीं तथा संहृत्य च धनैः सार्धं जले तस्मिन्नेवध्ययत् ततः कलावती कन्या नावलोक्य निजं पतिं शोकेन माता तत्र रुदन्ति चापतद्भुवि दृष्ट्वा तथा विधां कन्यां न दृष्ट्वा तत्पतिं तरिं भीतेन माता साधु किमाश्चर्यमिदं प्रीति चिन्त्यमाना सते सर्वे बहुपुस्तरिवाहका ततो लीलावती साध्वी दृष्ट्वा च विह्वला सती विल्लापाति दुःखेन भर्तारं चेदमब्रवीत् इदानीं नौकया सार्धम् अदृश्यो भूतलक्षिता न जाने केन देवेन हेलया चापहारिता सत्यदेवस्य माहात्म्यं किं वा ज्ञातुं न शक्यते इत्युक्त्वा विल्लापात तत्र ते स्वजनैः सह ततो लीलावती कन्यां क्रोडे कृत्वा रुरोध च तथा कलावती कन्या नष्टे स्वामिनि दुःखिता कृत्वा पादुकां तस्य अनुगन्तुं मनो दधे कन्यायाः सरितं दृष्ट्वा सभार्यः सज्जनो वनिकति शोकेन सन्तप्तः चिन्तयामास धर्मवित् हृतो हि सत्यदेवेन जामाता सत्यमाया सत्यपूजां करिष्यामि यथा विभवविस्तरे इति सर्वं समाहूय कथयन् स मनोरथं नत्वा च दण्डवद्भूमौ सत्यदेवं पुनः पुनः ततः सृष्टा सत्यदेवो गगनाद् वनिजं प्रति जगाद वचनं चेदं नैवेद्यं
वेद्यं चावमन्ये च आगता स्वामिनं द्रष्टुं मतो दृश्यो भवत्पति गृहं गत्वा प्रसादं च भुक्त्वा जायाति चेत् पुनः लब्धवर्ते सुता साधौ भविष्यति न संशयः ततस्तत्प्रणदं वाक्यं श्रुत्वा गगनमण्डले क्षिप्रं तदा गृहं गत्वा प्रसादं प्रतिगृहे च पश्चात् पुनरागत्य पतिं नाभिजनयिषा ततः कलावती तुष्टा जगात् पितरं प्रति हितात् गृहं यामो विलम्बं कुरुषे गतं तत्श्रुत्वा कन्यका वाक्यं सन्तुष्टो भूत्वनि श्रुता पूजनं सत्यदेवस्य कृत्वा बहुविधानतः धनेर्बन्धुजनैः सार्धं जगां निजमन्दिरं मासि मासि च संक्रान्त्यां पूजां कृत्वा यथाविधि लोके सुखं भुक्त्वा चान्ते सत्यपुरं ययो अथ चान्यत्र वक्ष्यामि शृणुध्वं मुनिषत्तमा जय जय श्री सत्यनारायण व्रतकथायां षष्ठः आसीत् वंशध्वजो राजा प्रजापालं तत्पर प्रसादं सत्यदेवस्य त्यक्त्वा दुःखमवाप स एकदा श्रवणं गत्वा हत्वा बहुविधान् मृगान् आगत्य वटमूले च दृष्ट्वा सत्यस्य पूजनं गोपा कुर्वन्ति सन्तुष्टा नृत्यगीतपरायणा राजा दृष्ट्वा तु दर्पेण नागतो नृणां स ततो गोपगणाः सर्वे प्रसादं नृपसन्निधौ संस्थाप्य पुनरागत्य भुक्त्वा सर्वे यथेच्छितं तत्प्रसादं परित्यज्य राजा दुःखमवाप्तवान् तस्य पुत्रशतं नष्टं धनधान्यादिकं त्यजत् सत्यदेवेन तत्सर्वं नाशितं मम निश्चितं तत्रैव गच्छामि यत्र देवस्य पूजनं मनसेति निश्चित्य यो गोपालसन्निधिं ततो सत्यदेवस्य पूजां गोपगणैः भक्तिश्रद्धान्वितो भूत्वा चकार विधिना नृप तद्व्रतस्य प्रभावेन धनपुत्रान्वितो भवत् इह लोके सुखं भुक्त्वा पश्चात् सत्यपुरं जयो जय जय श्री अस्कन्धकाने रेवाखण्डे श्री सत्यनारायण व्रत कथा संपूर्ण ओम श्री सत्यनारायणार्पणम् अस्तु जय इदं कुरुते सत्यव्रतं परम दुर्लभं शृणोति च कथां पुण्यं भक्तियुक्तेन चेत्सा धनधान्यादिकं तस्य भवेत् सत्यप्रसादतः दरिद्रो लभते वित्तं बद्धोमुच्येत् बन्धनात् भीतो भयात् प्रमुच्येत सत्यमेव न संशयः इप्सितं च फलं भुक्त्वा चान्ते सत्यपुरं व्रजेत् इति वा कथितं विप्रा सत्यनारायणव्रतं यत् कृत्वा सर्वदुःखेभ्यो मुक्तो भवन्ति मानवः विशेषतः कलियुगे सत्यपूजा फलप्रदा केचित् कालं वदिष्यन्ति सत्यमीशं तमेव हि सत्यनारायणं केचित् सत्यदेवं तथा परे नानारूपधरो भूत्वा सर्वेषां इप्सिता प्रदा भविष्यति खलो विष्णु सत्यरूपी सनातना ज इदं पठते नित्यं शृणोति मुनिषत्तमा तस्य नश्यन्ति पापानि सत्यदेव प्रसादतः ओम श्री सत्यनारायण अर्पणम् अस्तु यदक्षरपथभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद पुरुषोत्तम कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा नरतस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय इति समर्पयेत्। जय श्री सीताराम जय श्री